ओम नमः शिवाय। ये विशेष साधना उन लड़कियों के लिए जो शादी करना चाहती हैं, लेकिन उनको ये नहीं पता है कि मेरा जीवन साथी कहाँ मिलेगा, कौन होगा। लेकिन उनको दिमाग में ये है कि वो जीवन साथी होना चाहिए जो मेरे लिए सबसे उपयुक्त हो, जो सबसे बेहतर हो और जिसके साथ मेरा पूरा जीवन बहुत अच्छे से गुजरे। तो ये साधना जो मैं बता रहा हूँ, जो मैं मंत्र अभी आपको देने वाला हूँ, मैं मंत्रोच्चार करूँगा, जिसके साथ साथ आपको भी मंत्रोच्चार करना है। अगर आप मंत्रोच्चार कर सकती हैं तो बहुत अच्छा, अगर मंत्रोच्चार नहीं कर सकती हैं तो आप इसका श्रवण कीजिएगा। और श्रवण के साथ साथ आपको एक एक बेलपत्र जो है भगवान शिव के ऊपर, शिवलिंग के ऊपर आपको अर्पित करना है। आप ऐसा करके कीजिए और देखिए आपको क्या फ़ायदा होता है। 45 दिन की साधना है। कल आप इसे रात्रि प्रहर में करेंगे और दूसरे दिन से, यानी कि कल के बाद, आप इसे सुबह 6-7 बजे, सुबह का जो समय होता है, प्रातःकालीन जो पूजा का जो वक्त होता है, जो सबसे बेहतर होता है, तो सुबह के समय आप करेंगे। सबसे बेहतर अगर वक्त कहा जाए तो साधना करने के लिए होता तो है 3:20 से 3:40। अगर इस समय करते हैं तो बहुत ही ज़्यादा अति प्रभावशाली है, शीघ्र लाभकारी वैसा कुछ होता है। कर सकते हैं बहुत अच्छा, नहीं कर सकते हैं तो आप 6-7 बजे कीजिए, ठीक है। लेकिन वो करेंगे तो बहुत और जल्दी और कम समय में ये फलदायी हो जाए, वो आप अपनी सुविधा के अनुसार आप कर सकते हैं। ये विशेष बात जरूर बोलूँगा कि किसी भी स्थिति में साधना बीच में छूटनी नहीं चाहिए, क्योंकि आपका एक दिन का भी साधना छूटने का मतलब होता है कि आप वापस से जीरो पे आ जाएंगे। तो साधना वो, अगर मैंने 45 दिन बोला है तो 45 डेज एट एनी how, किसी भी सिचुएशन में आपको करना है। किसी भी संशय में मन नहीं रहेंगे कि ऐसा हो गया तो वैसा हो गया, कुछ भी नहीं, बस जस्ट कीजिए आप, साधना फलदायी होगी। हाँ, अच्छे मन से, सच्चे मन से, सच्ची भावना से, निष्ठा से, मन में संशय लेकर नहीं, होगा नहीं होगा या पता ना क्या है ये वो 10 बातें नहीं, समर्पण ईश्वर को, उमानाथ को, महादेव को, उस समर्पण के साथ आप ये साधना करें। तो मैं बताता हूँ कि आगे आपको क्या करना है। आप उचित स्थान पर बैठ जाइए, आंखें बंद कर लीजिए और उमापति जो भगवान शिव का ही स्वरूप है, ध्यान कीजिए। और मैं जो मंत्र बोल रहा हूँ, इस हर एक मंत्र के साथ आप एक एक बेलपत्र आप शिवलिंग पर अर्पित करते जाएंगे। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथैश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथैश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथैश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं। देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदम कामप्रदम देहि मे पतिम यथा ऐश्वर्य यथा आरोग्यम च स्वधर्मे रत मानसम। ओम उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं यथा ऐश्वर्य यथा आरोग्यं च। स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं, यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं, यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं, यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं, यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं, यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं, यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं, यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं, यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। ॐ उमापतये नमः। कामदं कामप्रदं देहि मे पतिं, यथा ऐश्वर्य यथा आरोग्यं च स्वधर्मे रतमानसम्। इस तरह आपने 108 बार बेलपत्र को अर्पित किया। अब उमापति भगवान शिव से नमन करते हुए प्रार्थना कीजिए कि मैं ये 45 दिन की साधना का संकल्प ले रही हूँ। मैं प्रतिदिन इस साधना को आपको अर्पित कर रही हूँ। हे उमापति शिव, जिस तरह माँ पार्वती आपकी साधना की थी और आपने आशीर्वाद रूप में, आप स्वयं वर के रूप में उन्हें प्राप्त हुए थे, मेरे मन में भी एक उत्तम वर की इच्छा है। मेरे लिए वो उत्तम वर कौन होगा, आप बेहतर जानते हैं। मेरे जीवन में उसे कैसे लाना है आपको पता है। मैं अपने आप को आपको समर्पित करती हूँ ओम नमः शिवाय। जब ये आप प्रार्थना कर लेंगी, उसके बाद आप प्रतिदिन 45 दिन तक आप ये बेलपत्र चाहे वो मानस रूप में हो या वास्तविक रूप में हो, आप अर्पित करेंगे साधना के समय। और साथ ही साथ आप इसे मानस रूप से, ये 45 दिन का जो समय है, मानस रूप से आप इसे सांसों की माला बना के, सांसों की माला का मतलब होता है आप सांस लेती हैं और सांस निकालती हैं, इसे सांसों की माला कहते हैं। आप निरंतर इस मंत्र को याद करके आप इसे उठते बैठते चलते, जहाँ भी आप काम कर रही हैं, कुछ भी कर रही हैं, आप इस मंत्रोच्चार को करते रहिए, करते रहिए, करते रहिए। आप देखेंगी आपको कैसे आपके सामने वो चीज़ें, वो स्थितियाँ बनेगी जिससे कि आपको मनोवांछित वर मिलेगा। अगर आपको ये लगता है कि आप किसी खास स्थिति में आप मंत्रोच्चार जप नहीं कर पाते हैं, मन ही मन, मानस रूप से मन ही मन करना, कोई ज़रूरी नहीं है कि आपको आवाज़ करके तेज़ स्वर में बोलना है। आप मनसा जप से भी, सांसों की माला से अंदर ही अंदर आपकी जप चल रही है, लेकिन फिर भी आप नहीं कर रहे हैं, तो आप इसका श्रवण निरंतर आप कर सकते हैं। ये सारा कुछ जब भी हम साधना करते हैं तो कोई ऐसा इसका ये नियम नहीं होता, रूल नहीं होता कि ऐसा करेंगे तो ऐसा होगा ही। ये सब आपके आस्था, आपके जो आपने समर्पण पे निर्भर करता है, आपकी भक्ति पे निर्भर करता है। आपकी भक्ति, क्योंकि मैं सिर्फ एक माध्यम हूँ जो आपको रास्ता बता रहा हूँ, देने वाले ईश्वर उमापति हैं। तो ये आपको उनसे, मैंने आपको वो रास्ता बना दिया, मैंने वो आपको मंत्र दे दिया, लेकिन कनेक्ट आपको करना पड़ेगा अपने आप से, क्योंकि इस मंत्र में वो शक्ति है कि अगर आप इस शक्ति के साथ अपनी भक्ति को जोड़ते हैं तो जो आपके मन में इच्छा है मनवांछित वर का, उसकी ज़रूर प्राप्ति होगी। ओम नमः शिवाय।